ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। सर्वेभ्यः नमो नमः। मम नाम प्रियंका मान्धाता। अहं श्री राजीव गान्धी परिसरे शिक्षाशास्त्री द्वितीयवर्षे पठन्ती अस्मि। अद्य मम विषयः अस्ति पर्यावरणशिक्षा। तत्र कथम् अनुभवजन्यशिक्षणं दातव्यम् इति अत्र मया उच्यते। आदौ पर्यावरणम् इति शब्दं जानीमः। परि आवरणम् इति द्वाभ्यां शब्दाभ्यां पर्यावरण इति शब्दं निष्पन्नं भवति। अस्य अर्थः एवमस्ति, अस्मान् परितः यानि पञ्चभूतानि सन्ति तेषां समवाय एव पर्यावरणम् इति पदेन व्यपदिश्यते। मनुष्यः यत्र निवसति, यत् खादति, यच्च वस्त्रं धरति, यज्जलं पिबति, यादृशं पवनं सेवते तत्सर्वं पर्यावरणम् इति शब्देन अभिधीयते। अधुना पर्यावरणस्य समस्या न केवलं भारतस्य किन्तु समस्तविश्वस्य इयं महती समस्या विद्यते। सर्वत्र प्रदूषणमेव। अतः अद्यावधिपर्यन्तं मनुष्यः यत्किमपि प्राप्नोति व्यवहरति तत्सर्वं प्रकृतेः कारणादेव। प्रकृते यथा संवेदना दर्शयति मनुष्याणां कृते तथा संवेदना मनुष्याः न प्रदर्शयन्ति इति मम अनुभवः आसीत्। तथैव मनुष्यः प्रकृतितः एव बहु किमपि शिक्षां गृह्णाति। कथमित्युक्ते वृक्षतः पत्राणि अधः पतन्ति। तद्दृष्ट्वा मनुष्यः अवगच्छेत् यत् यावत्पर्यन्तं स्वस्य कार्यं समाप्तिः न भवति तावत्पर्यन्तं कार्यस्य त्यागं न कर्तव्यमिति। तथैव फलन्ति वृक्षाः विनम्रशिलाः भवन्ति एवं च अधः धराशायी भवन्ति। तथैव मनुष्यः अपि तद्दृष्ट्वा अवगच्छेत् यत् सः अपि विनयशीलः गुणः प्रकृतितः अवगच्छति। मनुष्यः प्राकृतिकपरिवेशे वसति स्थापनम् अकृत्वा कृत्रिमपरिवेशे वसति स्थापनं कर्तुं वाञ्छति। तथैव सूर्यतापं विहाय विद्युत् इत्यस्य उपयोगं नाम वायुः इत्यादीनां प्राकृतिकवस्तूनाम् उपयोगं विहाय वैद्युतिकप्रयोगं बहु कुर्वन्ति। तत् किं भवति, कालान्तरे ते रुग्णाः भवन्ति, पुनः रोगकारणात् औषधस्य सेवनं कुर्वन्ति एवं चिकित्सकः प्रकृत्याः सहयोगं स्वीकुर्वन्तु इति वदति। अतः मनुष्यः यत् कर्मं करोति तत्सर्वं प्रकृतिः मुकसाक्षिरूपेण तत् अनुभवति इति मम अनुभवः आसीत्। अनुभवजन्य अधिगमः इत्यस्य कोऽर्थः इत्युक्ते अनुभवः मनुष्याणां जन्मतः एव भवति। मनुष्यः शिशुकालात् एव अनुभवं मनसि स्थापयति। व्यावहारिक अनुभवः भवतु वा जागतिक अनुभवः वा भवतु। व्यावहारिक अनुभवैः साकं यदा सः सक्रियप्रयोगः करोति तदा एव तस्य अनुभवजन्यज्ञानं स्थिरं तिष्ठति। अतः उच्यते एक्सपेरिमेंटल लर्निंग इज द प्रोसेस ऑफ लर्निंग by doing. By engaging students in hands-on experience and reflection, they are better able to connect theories and knowledge learned in the classroom to real situations. कक्षा शिक्षणे यत् अनुभवं छात्रः प्राप्नोति तत्सर्वम् अनुभवं व्यावहारिकजीवने कथं सहकरोति
यदा सः अनुभवः प्रयोगं करोति तदा एव तत् अनुभवजन्य अधिगमः सफलं भवति। अत्र छात्रः यत्किमपि पश्यति प्रत्यक्षरूपेण वा परोक्षरूपेण पश्यति तत् तेषां मनोमण्डले स्थिरं तिष्ठति। तेषाम् इच्छानुगुणम् आवश्यकतानुगुणं स्वतन्त्ररूपेण शिक्षा अत्र प्रदीयते। अतः शिक्षकः कक्षातः बहिः प्रकृतौ प्राकृतिकवातावरणस्य अनुभवः प्राप्तुं तं प्रेरयति। बालकः स्वस्य इच्छानुसारं यत्किमपि करोति तत् सर्वम् अवगच्छति अपि। यथा कदा किं पठिष्यति, कदा पठिष्यति, किं वा पठिष्यति इत्यस्मिन् विषये सः अत्र स्वतन्त्रः भवति। पुस्तकीयज्ञानं कृत्रिमं भवति, तेन च अधिगमः स्पष्टः न जायते। अतः अनुभवजन्यज्ञानं तस्य मनोमण्डले स्थिरं तिष्ठति। यत् सः पश्यति तत् कदापि न विस्मरति इत्यर्थः। अनुभवजन्यज्ञानस्य विविधस्तराः सन्ति। यथा चत्वारस्तराः, यथा अनुभवानां संरचना, चिन्तनशील अवलोकनम्, अमूर्तसङ्कल्पनाकरणं, सक्रियप्रयोगः इति। अनुभवानां संरचना कथं भवति इत्युक्ते यदा शिक्षकः, उदाहरणस्वरूपं यदा शिक्षकः जलचक्रविषये पाठयति तदा छात्रः तत् जलचक्रं कदा अवगच्छति इत्युक्ते सः यदि पूर्वानुभवेन कुत्रापि जलं दृष्टम् अथवा सागरे वा महासागरे वा नद्यां वा जलं दृष्टं चेत् तत् कथं जलस्य निर्माणं भवति अथवा जलचक्रस्य निर्माणं कथं भवति, पुनः वृष्टिरूपेण तत् धरातलं कथम् आगच्छति इति तत् अवगच्छति। तद्भवति अनुभवानां संरचना। चिन्तनशील अवलोकनं, तदनन्तरं सः किं करोति, चिन्तनशीलम् अवलोकनं करोति। नाम छात्र यत् पूर्वानुभवं छात्रस्य भवति तत् सः विचारं करोति, दृष्ट्वा तत् अधिगच्छति इत्यर्थः। तदनन्तरम् आगच्छति अमूर्तसङ्कल्पनाकरणम्। अमूर्तसङ्कल्पना इत्युक्ते स्वस्य अनुभवाधारेण सः विचाराणां मन्थनं करोति, एवं च सिद्धान्तनिर्माणं करोति, विश्लेषणात्मकनिर्णयः नयति। तदनन्तरम् अन्ते आगच्छति सक्रियप्रयोगः। विश्लेषणस्य अनन्तरम् एतस्य प्रयोगः कथं कर्तव्यम् इति सः छात्रः सम्यक्तया अवगच्छति। अनुभवजन्य अधिगमस्य विशेषता। अत्र विशेषता का इत्युक्ते तस्य छात्रस्य सृजनात्मकशक्तेः विकासः भवति, आलोचनात्मकचिन्तनम् उत्पद्यते, समस्यायाः समाधानं कर्तुं सक्षमः भवति, नेतृत्वगुणस्य विकासः भवति, दलनिर्माणक्षमतायाः उत्पादनं भवति, रचनात्मकतायाः विकासः अपि भवति, सम्प्रेषणकौशलस्य विकासः भवति, व्यक्तित्वस्य च विकासः भवति, इत्यादि गुणानां विकासः भवति। अनुभवजन्यशिक्षणविधयः के सन्ति इत्युक्ते इंटर्नशिप, लर्निंग बाय डूइंग अथवा कृत्वा अधिगम, सः कार्यं कृत्वा अधिगच्छति। अभिनयविधि, अभिनयमाध्यमेन शिक्षकः तत् पर्यावरणसम्बन्धं किमपि सूचना दातुमिच्छति चेत् तत् सफलं भवति। कथाकथनविधि, यथा अत्र एका कथा उच्यते, यथा मानसः इति नामधेयः
एकः आढ्यपरिवारस्य बालकः अस्ति। एकस्मिन् नगरे बृहत् अट्टालिकायां वसति स्म। सुबलः नामक कश्चन गृहशिक्षकः प्रतिदिनं तं पाठयति स्म। किं पाठयति इत्युक्ते गौः दुग्धं ददाति, अश्वः धावति इति। परन्तु गृहशिक्षकेण छात्रः अथ गौरित्यत्र पदार्थः कः इति विषये प्रत्यक्षरूपेण कदापि न अध्यापयति। कालान्तरे गृहशिक्षकस्य परिवर्तनं जातं। सम्प्रति तस्य स्थाने अन्य एकः शिक्षकः पाठयितुम् आगच्छति। अध्यापकः छात्रं पूर्वपाठम् अपृच्छत् यत् इति किं पूर्वं मानसः भवान् अधीतम् इत्युक्ते सः वदति गौः दुग्धं ददाति, अश्वः धावति इति मया अधीतं। तदा शिक्षकः पृष्टवान् अथ गौरित्यत्र कः पदार्थः? कालान्तरे पदार्थः इति। अहं कालान्तरे भवतां कृते दर्शयामि इति छात्रः वदति। 10 निमेषानन्तरं गृहस्य अधः कोऽपि दुग्धदाता आगच्छति एवं च वदति दुग्धं दुग्धम् इति। तदा एषः छात्रः तम् अध्यापकं नीत्वा दुग्धदातारं प्रदर्श्य अवदत् एषः गौः इति। अत्र अवधेयम् अंशम् अस्ति यत् छात्रस्य अत्र दोषः अपि तु अध्यापकस्य प्रक्रियायां वा पाठने दोषः। अतः गौ दुग्धं ददाति इति पुस्तकीयपाठं पठनेन न पर्याप्तः, किन्तु प्रकृत्याः अथ गौरित्यत्र कः पदार्थः इति छात्रः अवगच्छति। एवमेव कथामाध्यमेन शिक्षकः छात्राणां कृते अनुभवम् आधारितशिक्षणं दातुं शक्नोति। तथैव प्रत्यक्षविधिः अत्रापि कथायां वर्तते। सेवामाध्यमेन अधिगमः एवं च बहिर्कार्यक्रमाणाम् आयोजनं कृत्वा अपि अधिगमः सुदृढं भविष्यति। अनुभवजन्यशिक्षणे शिक्षकस्य भूमिका किं भवति इत्युक्ते छात्रः कक्षायां छात्रकेन्द्रितकक्षायाः निर्माणं भवेत्। कक्षाशिक्षणे अनुभवानां सकारात्मकदृष्टिकोणस्य निर्माणं भवेत्। छात्राणां रुच्यानुगुणं गतिविधीनां योजनानिर्माणं कृत्वाधिगमार्थं छात्राणां कृते अवसरः प्रदानं। छात्राः स्वयं समस्यायाः समाधानं कथं कुर्युः तन्निमित्तं शिक्षकः प्रेरणा दद्यात्। छात्राणाम् अनुभवानां समये समये मूल्याङ्कनं विधानं, तेषां निर्णयक्षमतायाः चिन्तनशक्तेश्च वर्धनम्, अभिप्रेरणाप्रदानं, विविधकार्यक्रमाणाम् आयोजनम् इति। अत्र चित्रे अपि द्रष्टुं शक्यते कथं शिक्षकः छात्रान् प्रेरयति इति। अत्र अन्ते एवं वक्तुं शक्यते एतत् शिक्षणं प्रकृतेः शिक्षणम्, अनुभवाधारितशिक्षणं, परियोजनाविधिः कृत्वाधिगम इत्यादि माध्यमेन सफलं भविष्यति। छात्राणां व्यावहारिकजीवने अपि एतत् शिक्षणं सहकरोति। अतः शिक्षकः अपि अनुभवाधारेण पाठनं कुर्यात्। एतत् शिक्षणेन अधिगमः स्थिरं तिष्ठति। अतः उच्यते एवं च पर्यावरणस्य संरक्षणार्थं छात्राणां कृते शिक्षकः प्रेरणा ददात्। अतः विद्यालये प्रकृतेः शिक्षणार्थम् एकं कालं सः प्रकल्पयितुं शक्यते। छात्राः कथं पुनः
वर्यवस्तूनाम् अथवा तस्य संरक्षणार्थम् अथवा तस्य रीयूज कथं भवति तन्निमित्तं प्रयासं कुर्यात्, तत् विषये बोधनं शिक्षकः कुर्यात् एवं जन्मदिनस्य अवसरे वृक्षारोपणं कुर्यात्। विद्यालये पर्यावरणसंरक्षणाय कार्यक्रमाणाम् आयोजनं कर्तव्यम्। प्राकृतिकसंसाधनानां सदुपयोगं कथं करणीयं तत्विषये चिन्तनं कर्तुं शक्यते।